वेल्कं टु दैवास् दैविकं वन्दे वन्दारुमन्दारम् इन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधती वदने मुरारेः प्रेमत्रपाप्रनिहितानि गतागतानि माला दृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलिताक्षम् अधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषम् अनङ्गतन्त्रम् आकेकरस्थितकनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्ग नायाः भावन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कालाम्बुदालिललितो रसिकैटभारेः धाराधरे स्फुरति या तडितङ्गनेव मातुः समस्तजगता भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजि मधुमातिनिमन्मतेन मय्या पतेतदिहमन्तरमीक्षणार्धं मन्दालसं च मकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विशोपी ईषन्निषीधतुमयि क्षणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययाधयार्द्रदृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्ठां पुष्टिं कृशिष्ट मम पुष्करविष्ठरायाः दध्या ध्या बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ दुष्कर्म चिराय दूरं नारायणप्रणयिनी ना नयनाम्बुवाकः धीर्देवतेति गरुडध्वजसुन्दरीति शाकम्बरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलय केलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोस्तु नालीकनाय नमोस्त दुग्धोधति जन्म भूम्य नमोस्त सोमामृतसोधराय नमोस्तु नारायणवल नमोस्त हेमाबुजपीटिकाय नमोस्तु भूमंडलनायिका नमोऽस्तु देवादिदयापरायै नमोस्तु शार्घायुतवल्लभायै नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोस्तु कान्त्यै कमलेक्षनायै नमोस्तु भूत्यै भुवनप्रसूत्यै नमोस्तु देवादिभिरर्चितायै நமோஸ்து நந்தாத்மஜ வல்லபாயை சம்பத் कराणि सकलेन्द्रियनन्दनानि साम्राज्यधानविभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरितोत्तरनोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यं दिक् कस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीं अशेषलोकाधिनाथगृहिणीम् अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुनापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रम् अकृत्रिमं दयाः स्तुवन्ति ये स्तुतिभिरमुभिरन्वहं त्रयी त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनः भवन्ति ते भुवि बुधभावि ताशयाः इति श्रीमत् श्रीकनकधारास्तोत्रं समर्पयामि